शुक्लाम्बरं धरं विष्णुं शशीवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगभिर्यानिगम्यम् वन्दे विष्णु भवभयहरणं सर्वलोकैकनाथम् ॐ मङ्गलं भगवान् विष्णुः मङ्गलं गरुणध्वजः मङ्गलं पुण्डरीकाक्ष मङ्गलाय तनोहरी यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुवन्ति दिव्ये स्तवैर्वेदे साङ्गपदक्रमोपनिषदैर्गायन्ति यः ध्यानावस्थितः तन्न तेन मनसा पश्यन्ति यं योगिनो यस्तानं न विदुः सुरासुरगणादेवाय तस्मै नमः ॐ त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रोविणं त्वमेव त्वमेव सर्वं मम देवदेव ॐ विष्णवे नमः ॐ विष्णवे नमः ॐ विष्णवे नमः